ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇಂತಹ ಶುಕ್ರವಾರ ಹಿಂದಿರುಗಿ ಬರಬೇಕೆಂದರೆ ಇನ್ನೂ ಒಂದು ವರ್ಷ ಕಾಯಬೇಕು. ಯಾಕಂದ್ರೆ ಇವತ್ತು ಕಾರ್ತಿಕ ಮಾಸದ ಕೊನೆಯ ಶುಕ್ರವಾರ. ಈ ದಿನ ನಾವು ವಿಷ್ಣು ಪತ್ನಿ ಪದ್ಮಾವತಿ ತಾಯಿಯ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಬದುಕಿನಲ್ಲಿರುವ ಎಲ್ಲ ತಾಪತ್ರಯಗಳು ತುಂಬಾ ಬೇಗ ನಾಶವಾಗುತ್ತವೆ. ದಟ್ಟ ದರಿದ್ರತೆಯೂ ಕೂಡ ದೂರವಾಗುತ್ತದೆ. ಬೇಡಿದ ಫಲಗಳೆಲ್ಲ ದೊರೆಯುತ್ತವೆ. ಸುಖ ಸಮೃದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ದುಃಖ ನಾಶವಾಗ್ತದೆ ಮತ್ತು ದುಷ್ಟಶಕ್ತಿ ಕಾಟ ದೂರವಾಗ್ತದೆ. ಇವತ್ತು ಶ್ರೀದೇವಿ, ಭೂದೇವಿ ಹಾಗೂ ವೆಂಕಟೇಶ್ವರ ದೇವರಿಗೆ ತುಪ್ಪದ ದೀಪವನ್ನು ಹಚ್ಚಿ ನಂತರ ಗೋಧಿಯ ಪಾಯಸವನ್ನು ನೈವೇದ್ಯವಾಗಿ ಅರ್ಪಿಸಿ. ಹೀಗೆ ಮಾಡುವುದರಿಂದ ತುಂಬ ಬೇಗ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ದತ್ತಾತ್ರೇಯ ಗುರುಗಳಿಗೆ ಎಷ್ಟು ಸಹೋದರರಿದ್ದಾರೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ 2. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು GN Shetty. GN ಶೆಟ್ಟಿಯವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಭೂದೇವಿ ತಾಯಿಯ ಇನ್ನೊಂದು ಹೆಸರೇನು? A Narasimhe, B Padmavati, C Varahi, D Indrani. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ವಿಷ್ಣು ಪತ್ನಿ ಪದ್ಮಾವತಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ವಿಷ್ಣು ಪತ್ನಿ ಪದ್ಮಾವತ್ಯೈ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ಅಗರಬತ್ತಿ ಸ್ಟ್ಯಾಂಡನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಅಗರಬತ್ತಿ ಸ್ಟ್ಯಾಂಡನ್ನು ಖರೀದಿಸಬಹುದು. ವೆಂಕಟೇಶ ಪ್ರಿಯೇ ಪೂಜೆ ಕ್ಷೀರಾಬ್ಧಿ ಶುಭೇ ಕಾರುಣ್ಯಕಲ್ಪಲತಿಕೆ ಪದ್ಮಾವತಿ ನಮೋಸ್ತುತೇ. ಓಂ ಶ್ರೀ ವಿಷ್ಣುಪತ್ನ್ಯೈ ನಮಃ. ವೆಂಕಟೇಶ ಪ್ರಿಯೇ ಪೂಜೆ ಕ್ಷೀರಾಬ್ಧಿ ಶುಭೇ ಕಾರುಣ್ಯಕಲ್ಪಲತಿಕೆ ಪದ್ಮಾವತಿ ನಮೋಸ್ತುತೇ. ಓಂ ಶ್ರೀ ವಿಷ್ಣುಪತ್ನ್ಯೈ ನಮಃ. ವೆಂಕಟೇಶ ಪ್ರಿಯೇ ಪೂಜೆ ಕ್ಷೀರಾಬ್ಧಿ ಶುಭೇ ಕಾರುಣ್ಯಕಲ್ಪಲತಿಕೆ ಪದ್ಮಾವತಿ ನಮೋಸ್ತುತೇ. ಓಂ ಶ್ರೀ ವಿಷ್ಣುಪತ್ನ್ಯೈ ನಮಃ. ವೆಂಕಟೇಶ ಪ್ರಿಯೇ ಪೂಜೆ ಕ್ಷೀರಾಬ್ಧಿ ಶುಭೇ ಕಾರುಣ್ಯಕಲ್ಪಲತಿಕೆ ಪದ್ಮಾವತಿ ನಮೋಸ್ತುತೇ. ಓಂ ಶ್ರೀ ವಿಷ್ಣುಪತ್ನ್ಯೈ ನಮಃ. ವೆಂಕಟೇಶ ಪ್ರಿಯೇ ಪೂಜೆ ಕ್ಷೀರಾಬ್ಧಿ ಶುಭೇ ಕಾರುಣ್ಯಕಲ್ಪಲತಿಕೆ ಪದ್ಮಾವತಿ ನಮೋಸ್ತುತೇ. ಓಂ ಶ್ರೀ ವಿಷ್ಣುಪತ್ನ್ಯೈ ನಮಃ. ವೆಂಕಟೇಶ ಪ್ರಿಯೇ ಪೂಜೆ ಕ್ಷೀರಾಬ್ಧಿ ಶುಭೇ ಕಾರುಣ್ಯಕಲ್ಪಲತಿಕೆ ಪದ್ಮಾವತಿ ನಮೋಸ್ತುತೇ. ಓಂ ಶ್ರೀ ವಿಷ್ಣುಪತ್ನ್ಯೈ ನಮಃ. ವೆಂಕಟೇಶ ಪ್ರಿಯೇ ಪೂಜೆ ಕ್ಷೀರಾಬ್ಧಿ ಶುಭೇ ಕಾರುಣ್ಯಕಲ್ಪಲತಿಕೆ ಪದ್ಮಾವತಿ ನಮೋಸ್ತುತೇ. ಓಂ ಶ್ರೀ ವಿಷ್ಣುಪತ್ನ್ಯೈ ನಮಃ. ವೆಂಕಟೇಶ ಪ್ರಿಯೇ ಪೂಜೆ ಕ್ಷೀರಾಬ್ಧಿ ಶುಭೇ ಕಾರುಣ್ಯಕಲ್ಪಲತಿಕೆ ಪದ್ಮಾವತಿ ನಮೋಸ್ತುತೇ. ಓಂ ಶ್ರೀ ವಿಷ್ಣುಪತ್ನ್ಯೈ ನಮಃ. ವೆಂಕಟೇಶ ಪ್ರಿಯೇ ಪೂಜೆ ಕ್ಷೀರಾಬ್ಧಿ ಶುಭೇ ಕಾರುಣ್ಯಕಲ್ಪಲತಿಕೆ ಪದ್ಮಾವತಿ ನಮೋಸ್ತುತೇ. ಓಂ ಶ್ರೀ ವಿಷ್ಣುಪತ್ನ್ಯೈ ನಮಃ. वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूजे क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः। वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते। ॐ श्री विष्णुपत्न्यै नमः।